अथ श्रीशुक्रस्तोत्रम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याति यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः य पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेन् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामस्त्र्यमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितै अन्यवारे तु होरायां पूजयेद्। रोगार्तो मुच्यते रोगाद् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधि। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याति यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः य पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेन् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामस्त्र्यमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितैः। अन्यवारे तु होरायां पूजयेद् रोगार्तो मुच्यते रोगाद् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधि। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित। वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः। परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे। तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याति यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्। विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेन् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामास्त्र्यमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितैः। अन्यवारे तु होरायां पूजयेद् रोगार्तो मुच्यते रोगाद् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधि। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित। वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः। परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे। तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याति यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्। विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः य पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेन् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेद्राज्यं स्त्रीकामास्त्र्यमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितै अन्यवारे तु होरायां पूजयेद्। रोगार्तो मुच्यते रोगाद् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधि। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याति यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः य पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेन् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेद्राज्यं स्त्रीकामास्त्र्यमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितै अन्यवारे तु होरायां पूजयेद्। रोगार्तो मुच्यते रोगाद् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधि। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याति यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवै तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः। य पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेन् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामस्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितै। अन्यवारे तु होरायां पूजयेद्। रोगार्तो मुच्यते रोगाद् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधि। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित। वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेदवेदाङ्गपारगः। परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याति यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्। विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवै तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः। य पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेन् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामस्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितै। अन्यवारे तु होरायां पूजयेद्। रोगार्तो मुच्यते रोगाद् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधि। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित। वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेदवेदाङ्गपारगः। परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याति यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः। य पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेन् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामस्त्र्यमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितै। अन्यवारे तु होरायां पूजयेद्। रोगार्तो मुच्यते रोगाद् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधि।